प्रियप्रेक्षकाः अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः द्वितीय अध्यायात् समुद्धृतः 11तमः श्लोकः अहमत्र पठामि। अशोच्यानन्वशोचत्वं प्रज्ञावादांश्च भाषसे गदासु न गदासुंश्च नानुशोचन्ति पण्डिताः। अतः श्लोकस्य पदच्छेदः अशोच्यान् अन्वशोचः त्वं प्रज्ञावादान् च भाषसे गदासुन् अगदासुन् च न अनुशोचन्ति पण्डिताः। अतः श्लोकस्य अन्वयः भो अर्जुन त्वम् अशोच्यान् अन्वशोचः प्रज्ञावादान् च भाषसे गदासुन् अगदासुन् च पण्डिताः न अनुशोचन्ति। अनन्तरं श्लोकस्य अस्य आशयः अथवा सारः भगवान् कृष्णः इत्थम् अर्जुनं प्रति वदति भो अर्जुन त्वम् अविषयीभूतान् स्मृत्वा एव शोकं प्रकटयति ज्ञानी इति रीत्या भाषणं करोति च यथार्थप्राज्ञाः प्राणगतान् अगतप्राणान् च विचिन्त्य कथमपि दुःखं न कुर्वन्ति। धन्यवादः।